सुधा कान्ताक्षि पङ्केरुह सन्धिक्षीरकणोदितं निहदते जातो पुराणे श्रदो श्रेयस्साधनतां ददानमनिशं शैव प्रमोदावहं रुद्राक्षं हितरक्षकं तदमितं कुर्यात् सदा मङ्गलम्। सम्बन्धातिशयं सदा विरतयत्यागाङ्ग सद्भोगाङ्ग प्रतिभेदभिन्नतनः सत्यन्तसङ्गस्तुतम् लिङ्गाङ्गद्वयसामरस्य विलसश्चेतस्वरूपप्रदम् लिङ्गं श्रीकरमुत्तमं तदमितं कुर्यात् सदा मङ्गलम्। पीत्वा यत्परमं पवित्रममलं कैलासजल्योलस सर्वोदग्रवरप्रदेशपदवी सोपानवोऽयं सदा भक्त्या भूमितले समाहितगतिं सम्प्राप्नुवन्त्यादरात् तत्पादोदकमिष्टदं समधिकम् कुर्यात् सदा मङ्गलम्। लोकेशां भवमङ्गलाष्टकमिदं सर्वेषु सिद्धिप्रदम् भक्त्याय पठिते प्रवृत्तहृदय त्याग्यं सदेर्भिर्मोह श्रीनिर्वाणमुदातये विरचितं यो वा शृणत्याधरात् संस्थस्य सदाशिवः समधिकम् कुर्यात् सदा मङ्गलम्। हराः ॐ। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव गौरीपतीत्यङ्ग्रीकं स्मरामि। सावधानस्य लग्नः सावधान सुमुहूर्तः सावधान पार्वती परमेश्वर ध्यानं सावधानं। जय मङ्गलं जय नमः पार्वती।